पतिं विश्वस्याग्नेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणं परब्रह्मतत्त्वं नारायणः परः यच्च किञ्चिज्जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्यङ्गविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मघोषप्रतीकाशकुं हृदयं च शिलाभिस्थूलं हत्या कोशसन्निभं तस्य मध्ये महानद्भिर्विश्वाक्षरविश्वतोमुखः सोऽग्रभग्विभजन्तिष्ठन्नाहारमजरः कविः तिर्यगोर्धमुदश्यायीरश्मयस्तस्य सन्ततः सपातलमस्तकः योपां पुष्पं वेद भवति चन्द्रमा वा अपामाय अपां पुष्पं पुष्पवान् प्रजावाहन् वशवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अद्यतनं वेद आयतनवान् भवति आपो वै अग्निरायतनम् आयतनवान् भवति यो अग्नि अपामायतनम् आयतनवान् भवति यो वायो आयतनं वेद आयतनवान् भवति यैव योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपा एवं वेद योपातनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनम् आयतनवान् भवति आपो वै संवत्सरस्यायतनम्